व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। वृद्धिरादैच इति सूत्र विषये महाभाष्य व्याख्यानं चलति। तत्र ह्यस्तने संज्ञाधिकार संज्ञासंप्रत्यार्थः इति विषये विचारः सञ्जातः प्रचलत्यपि तत्र एकः आक्षेपः कृतः यत् तत्र संज्ञाधिकारः क्रियते चेत् तर्हि संज्ञासंज्ञसन्देहश्च इति भवति। क्रियमाणेऽपि संज्ञाधिकारे संज्ञासंज्ञोरसन्देहो वक्तव्यः। अत्र असन्देहः पदार्थः कः? यद्यपि वार्तिकमिदं ह्यस्तने व्याख्यातम्, किन्तु अत्र असन्देह शब्द विषये व्याख्यानं नैव जातम्। असन्देह अत्र न तत्पुरुष समासः अपि भवितुमर्हति, बहुव्रीहि समासोऽपि भवितुमर्हति। न संदेह इति असन्देहः, अविद्यमानः संदेहः यस्मिन् इति असन्देहः। यतो हि व्याकरणशास्त्रे असन्देह पदार्थ विषये तत्र यत् चिन्तनं विद्यते तत्सन्देहस्य प्रागभाव एव अभिमतः, न तु सन्देहस्य तत्ध्वंसाभावः। न संदेह असन्देह इत्युच्यते चेत् तर्हि संदेहस्य अत्र अत्यन्ताभावः सूच्यते। अविद्यमानः संदेहः यस्मिन् इति तत्र तस्य प्रागभाव एव, प्रागभावः एवं रूपेण तत्र विचारितः वर्तते। अतएव अत्र बहुव्रीहि समासः स्वीकृतः आचार्यैः। यद्यपि तत्र संदेह निवर्तकः शब्दः, असन्देह इति शब्दस्य अर्थः भवति संदेह निवर्तकः शब्दः। यद्यपि अत्र संदेहस्य अभावः इति न तत्पुरुषः इत्यपि भवितुमर्हति, किन्तु अभावस्य तत्र कथनं तत्र असंभवमिति कृत्वा असन्देहो वक्तव्यः इति भाष्यानुसारेण अत्र बहुव्रीहि समासः एव उचितः वर्तते इति प्रतिपादितमस्ति। अग्रे यद् वार्तिकं वर्तते आचार्याचारात् संज्ञा सिद्धिः, अर्थात् तत्र संज्ञाधिकार विधानस्य आवश्यकता नास्ति, तत्र आचार्याचारादेव तत्र सर्वं भवितुमर्हति। अत्र आचार्याचारात् संज्ञा सिद्धिर्भविष्यति इत्यत्र आचार इत्यस्य कः अर्थः? आचार इति शब्दस्य अर्थद्वयं तावता गच्छति, व्यवहारः उपचारश्च। आचार इत्यस्य उपचारात् इत्यर्थोऽपि भवति। आचारात् इत्यनेन तत्र तावत् व्यवहारः इत्यपि अर्थो भवति। तो अत्र कीदृशः अर्थः गृहीतव्यः इत्युक्ते अत्र
भाष्यकारः स्वयमेव वदति आचार्याणाम् उपचारात् आचार्याणाम् उपचारात् किमिदम् आचार्याचारात् आचार्याणाम् उपचारात्। तो अत्र उपचार इति शब्दस्य यः अर्थः अस्माभिः पूर्वम् उक्तः यत्र उपचारः इत्यर्थो भवति व्यवहार इत्यर्थो भवति। तो उपचारो नाम किम् इति विषये उद्योतकारः प्रकटयति उपचारो नाम गौणीवृत्तिः। उपचार इत्यस्य गौणीवृत्तित्यर्थोऽपि भवति। गौणीवृत्ति इत्युक्ते तत्र लक्षणा स्वीकरणीया स्यात्। अतएव उपचार इति शब्दस्य तावत् अर्थं सम्यक्तया प्रतिपादयति प्रदीपकारः स कथयति आचार्याणां व्यवहारात् इत्यर्थः। आचार्याणां ये व्यवहाराः सन्ति तत्तत् प्रयोगाः वर्तन्ते तेन तैः प्रयोगैः ज्ञायते यत् अत्र संज्ञाधिकारस्य आवश्यकता नास्ति। स्वयमेव तत्र ज्ञानं स्यात्। यतो हि व्यवहार इत्यस्य किं तात्पर्यम्? कथं व्यवहार इत्यर्थः आचार इत्यस्य कथनं वर्तते? एतस्य तात्पर्यम् इत्थमस्ति यत् शक्तिग्राहकेषु तत्र व्यवहार एव शक्तिग्राहक शिरोमणित्वेन कथितः वर्तते। शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्यात् व्यवहारतश्च। अत्र व्यवहारस्य चर्चा वर्तते। तादृशः व्यवहारः भवति। तत्र इयं संज्ञा अयं संगी एवं रूपेण तत्र व्यवहारः वर्तते सर्वत्र। यथा किमपि वस्तु आम्रफलं भवति तस्य आम्र इति संज्ञा भवति। एवं रूपेण यत्किञ्चित् वस्तु तस्य सर्वस्य वस्तुनः तत्र काचित् संज्ञा वर्तते। एतादृशः व्यवहारः वर्तते। तत्र व्यावृत्तिर्व्यवहारो वा संज्ञायाः प्रयोजनम् इतरव्यावर्तनम् इदम् आम्रफलं न तु बिल्वफलम् एवं रूपेण इतरव्यावर्तनम् आम्रफलमान इति रूपेण व्यवहारः। तो इत्थं संज्ञायाः यत् प्रयोजनं वर्तते तद् व्यवहारः इतरव्यावृत्तिश्च। तत्र मुख्यः संज्ञायाः प्रयोजनं वर्तते। मुख्यं प्रयोजनं व्यवहारः। अतएव व्यवहारादेव ज्ञायते इयं संज्ञा अयं संगी इति। अतएव तत्र यतो हि व्यवहारादेव शक्तिग्राहः उक्तः स च शक्तिग्राहक शिरोमणिः कथ्यते एवं रूपेण प्रतिपादितं। तत्र तावत् महामहोपाध्यायेन नागेशेन अग्रे तत्र विचारयति वार्तिककारः यथा लौकिक वैदिकेषु एवं भूतः व्यवहारः लौकिक प्रयोगेऽपि दृश्यते वैदिक प्रयोगेऽपि दृश्यते। संज्ञा विषयकः तत्र व्यवहारः तद्यथा लौकिकेषु वैदिकेषु कृतान्तेषु अत्र कृतान्त शब्दः सिद्धान्तेषु इति वक्तुम् उच्यते। एवं रूपेण लोके तावन्माता पितरौ पुत्रस्य जातस्य संवृत्ते अवकाशे नाम कुर्वाते देवदत्तो यज्ञदत्त इति। तत्र नामकरणस्य या चर्चा पूर्वं तत्र सञ्जाता दशम्यां पुत्रस्य इति प्रतीके पश्पसान्निके दशम्याम् उत्तरस्य जातस्य पुत्रस्य नाम विदद्यात् घोषवदाद्यन्तरस्थः कृतं वा कुर्यात् न तद्धिता एवं इत्यादि रूपेण तत्र प्रतिपादितमस्ति। तो माता पितरौ पिता नाम कुर्यात् इत्युक्ते तत्र मात्रः सह पिता तत्र तिष्ठति नाम संस्करणकरणाय अतएव माता पितरौ इत्युक्तं वर्तते। तो माता पितरौ पुत्रस्य जातस्य संवृते इत्यस्य किं तात्पर्यम्? तत्र नामकरण समये बहवः जनाः न स्युः। तत्र माता पितरौ स्यातां यः पुरोहितः स भवेत् अन्य कश्चन सहायकः भवेत् एवं रूपेण तत्र तादृशः संस्कारः क्रियते। तस्मिन् संस्कारे अधिकाः जनाः न भवन्ति इति कृत्वा अतएव लिखितम् अत्र संवृते।
समृतो श्रोतृजन असंवहिते गृहादौ इत्यर्थः। इत्यस्य तात्पर्यम् अत्र उक्तं वर्तते। अवकाशे, अवकाशे नाम यथा संप्राप्त काले नाम कुर्वाते, नामकरणं कुरुतः। अस्य देवदत्तः इति नाम, यज्ञदत्तः इति नाम। तयोः उपचारात्, तो तयोः माता पित्रोः उपचारात् व्यवहारात् अयं मम एतन्नामधेयः पुत्रः एवं रूपेण तथा उपचार व्यवहारात् अन्येपि जानन्ति। अन्ये तत्र ये प्रतिवेशिनः सन्ति, अन्ये ये तत्र सम्बन्धिनः सन्ति, अनन्तरं तत्र ये तत्र ग्रामवासिनः नगरवासिनः वा ये सन्ति, तस्यैव ग्रामस्य निवासिनः यस्मिन् गृहे तस्य जातस्य पुत्रस्य पिता माता पितरौ भवतः तेपि जानन्ति इयम् अस्य संज्ञा। तो एवं रूपेण लोके व्यवहारः भवति। वेदे याज्ञिकाः संज्ञां कुर्वन्ति स्फ्यो यूपश्चशाल इति, तत्र भवताम् उपचारात् अन्येपि जानन्ति इयम् अस्य संज्ञा। तत्र वेदे इत्यनेन वेदे तत्र यागादि विषयक कार्य विधायकानि यानि वैदिक वाक्यानि गृह्यसूत्र वाक्यानि श्रौतश्रुत वाक्यानि याज्ञिक कर्माणि तत्र ये तत्र यानि यानि वस्तूनि उपकरणानि च गृह्यन्ते तेषामपि नामकरणं भवति। यदा स्फ्यः, स्फ्यः इत्यस्य किं नामधेयं? स्फ्यः नाम तत्र खदिर्निर्मितम् एकं काष्ठं यस्य आकारः तत्र असि सदृशः भवति। तो असि सदृशः तत्र खड्गसदृशः खदिर्निर्मितः यज्ञसाधनकाष्ठविशेषः स्फयः कथ्यते। यूपः तत्र पशुबन्धनाय यूपस्य आवश्यकता भवति। यूपाय दारु इत्युदाहरणमपि सिद्धान्तकौमुद्यालोक सिद्धान्तकौमुदीं समागतम्। तत्र बिल्वमयो यूपः भवति, एवं रूपेण तत्र खदिर्मयः यूपो भवति इत्यादि तत्र विचारः दृश्यते। तो यूपः इत्यस्य संज्ञा भवति। तत्र तक्षणादि संस्कृतं पशु नियोजन यत् काष्ठं तद् यूपः इत्युच्यते। एवं यूपस्य अग्रे स्थाप्यमानं यूपबलय संज्ञकं यत् काष्ठं तत् काष्ठं चशाल इत्युच्यते। चशाल इत्यस्य संज्ञा भवति। तो एते शब्दाः, स्फय शब्दः, यूप शब्दः, चशाल शब्दः सर्वेपि तत्र यज्ञ विषये एतानि वस्तूनि तेषां नामानि च तत्र व्यवह्रियन्ते। अतः व्यवहारेण एतेषां तथा वर्तते। तत्र भवताम् उपचारात् अन्येपि जानन्ति। तत्र भवताम् उपचारात् ये तत्र याज्ञिकाः सन्ति तेषाम् उपचारात् तेषां तथा व्यवहारात् अन्येपि ये अन्ये जनाः यज्ञस्य अंगभूताः अपरे ये सन्ति तेपि जानन्ति एतस्य स्फय इति संज्ञा, एतस्य यूप इति संज्ञा, एतस्य चशाल इति संज्ञा। एवं रूपेण तत्र इयम् अस्य संज्ञा। तो इत्थं वेदेपि तत्र नामकरण विषये व्यवहारः दृश्यते। तो एवमेव अत्रापि वृद्धिरादैच इति सूत्रे यैव तावत् केचित् व्याचक्षणाः आहुः वृद्धि शब्दः संज्ञा आदैचः संज्ञिना। तो अत्रापि ये व्याख्याकाराः सन्ति तथा भगवन्तः भाष्यकाराः तत्र एव तत्र कात्यायनः तत्र कात्यायनाः एते सर्वे तत्र व्याख्यायन्ति। तथा वृद्धिः शब्दः संज्ञा आदैचः संज्ञिना एवं रूपेण तथा व्यवहारोऽपि तत्र वर्तते। तो इत्थं तत्र व्यवहारेण संज्ञासंज्ञी भावस्य ज्ञानं भवति। फलतः अथ संज्ञाधिकारः एवं रूपेण कश्चन नियमः कश्चन अधिकार विधानं न करणीयमिति वक्तुं शक्यते।
अपरे पुनः सिच वृद्धि परस्मैपदेषु इत्यत्र वृद्धि शब्दः वर्तते। तो अत्र सिच वृद्धि इत्युक्त्वा तत्र आकार इकार उकारान् उदाहरन्ति। अर्थात कुत्रापि आत्वं भवति, कुत्रापि ऐत्वं भवति, कुत्रापि औत्वं भवति। सिच वृद्धि परस्मैपदी सूत्रेण वृद्धि विधानेन। तो तेन ज्ञायते, तेन मन्यामहे यया प्रत्यायन्ते सा संज्ञा, ये प्रतीयन्ते ते संज्ञिनः। तो अत्र आकारा आकारः ऐकारः औकाराः केन प्रत्यायन्ते, कया प्रत्यायन्ते? तो वृद्धि शब्देन प्रत्यायन्ते, वृद्धि संज्ञया प्रत्यायन्ते। अतः इदं वृद्धि पदं संज्ञा वर्तते, संज्ञावाचकः वर्तते। ये प्रतीयन्ते ते संज्ञिनः, के प्रतीयन्ते? आकारः ऐकारः औकारः एते प्रतीयन्ते। अतः एते सर्वे संज्ञिनः सन्ति। अत्र यद्यपि विचारः यद्यप्युच्यते क्रियमाणेऽपि संज्ञाधिकारे संज्ञासंज्ञिनो असन्देहः वक्तव्यः। यत पूर्वं तत्र आक्षेपः कथितः, संज्ञाधिकारे करणेऽपि संज्ञासंज्ञिनो असन्देहः वक्तव्यः। तत्र असन्देहः स्यात्, अतएव संज्ञाधिकारे तत्र असन्देहः भवेत् इत्येव रूपेण कश्चन अन्यः नियमः करणीयः। एतस्य समाधानमपि भगवान् भाष्यकारः अथ च तत्र कात्यायनः तत्र विदधाति, समाधानं विदधाति। संज्ञासंज्ञसन्देहश्च संज्ञासंज्ञिनोश्च असन्देहः सिद्धः। कुतः? आचार्याचारादेव उक्तः आचार्याचारः। तो अत्र केवलं स्मरणं कृतं वर्तते, अत्र व्याख्यानं नास्ति। एतद् व्याख्यानं तु पूर्वमागतं। संज्ञासंज्ञसन्देहश्च आचार्याचारात् संज्ञा सिद्धि एवं रूपेण तादृशः विचारः सञ्जातः। अतः अयं विचारः यः तत्र संज्ञासंज्ञसन्देहश्च आचार्याचारादेव एवं रूपेण यत् समाधानं वर्तते तत्समाधानमपि करणीयं न भवति, यतोहि संज्ञासंज्ञिनो स्वयमेव ज्ञानं भवति व्यवहारादेव। अनाकृति, अत्र अपरं समाधानम् उच्यते। अनाकृति अथवा अनाकृति संज्ञा आकृतिमन्तः संज्ञिनः लोकेऽपि हि आकृतिमन्तः मांसपिण्डस्य देवदत्त इति संज्ञा क्रियते। अनाकृतिः इत्यस्य आकृति शब्दः महाभाष्ये जातिपर्यायत्वेनापि गृहीतः वर्तते। अनाकृतिः संज्ञा, अविद्यमाना आकृतिः जातिः यस्यां सा अनाकृतिः। अविद्यमाना आकृतिः यस्यां, आकृतिः नाम जातिः, यस्यां सा अनाकृतिः संज्ञा, आकृतिमन्तः संज्ञिनः। तो अनाकृतिः संज्ञा इति कथनं कथं जातं? यतोहि तत्र नित्यत्वे सति अनेक समवेतत्वं जातित्वम् इति जातेर्लक्षणं वर्तते। नित्यत्वे सति अनेक समवेतत्वं, संज्ञा बोधकः यः शब्दः भवति केवलं तत्र एकामेव व्यक्तिं बोधयति। तर्हि एकत्वात् तत्र जाति निर्धारणं न भवितुमर्हति। अतएव तत्र जातिबाधक दोषः व्यक्तेरभेदः इत्याकारकः दोषः तत्र भवति इति कृत्वा तत्र जातिर्न भवति इति कृत्वा अतएव अत्र अनाकृतिसंज्ञा, आकृतिमन्तः संज्ञिनः इति संज्ञिनः अधिकाः भवन्ति इति कृत्वा तत्र जातिः वक्तुं शक्यते इति आकृतिमन्तः संज्ञिनः। अतएव लोकेऽपि हि आकृतिमतः मासपिण्डस्य देवदत्त इति संज्ञा भवति।
तो अत्र देवदत्तः यः वर्तते सः संगी वर्तते। तो देवदत्त नामधेयः अनेके जनाः अपि भवितुमर्हन्ति, किन्तु देवदत्त शब्दः एकः एव भवति संज्ञावाचकः। अतः देवदत्तत्व जातिः इति न भवितुमर्हति, यतोहि शब्दः तत्र संज्ञावाचकः यः देवदत्त शब्दः सः एकः एव भवति। व्यक्तेरभेद इति जातिवाधक दोषस्य सत्त्वात् अत्र जातित्वं नैव स्वीक्रियते, किन्तु मांसपिण्डाः देवदत्तवाचकाः ये सन्ति बहवः सन्ति, तद्देवदत्तवाचित्व एवं रूपेण देवदत्तवाच्यत्व एवं रूपेण तत् देवदत्तवाच्यत्व धर्मः बहुषु भवितुमर्हेत्, तत्र जातिः स्वीकर्तुं शक्यते। एवमेव वृद्धि शब्दः तत्र संज्ञावाचकः, सः एकः, तत्र जातिः न स्वीकर्तुं शक्यते। अतः अनाकृति संज्ञा इति व्यवहारः तत्र वृद्धिशब्दैः भवितुमर्हति, किन्तु ये संज्ञिनः सन्ति आकारः ऐकारः औकारः ते अनेके सन्ति इति कृत्वा तत्र आकृतिः भवितुमर्हति, संज्ञित्वजातिः तत्र भवितुमर्हति। तो आकृतिमन्तः संज्ञा इति उक्तः। लोकेऽपि आकृतिमतः मांसपिण्डस्य देवदत्ति संज्ञा भवति, एवं रूपेण अत्र विचारः वर्तते। एवमेव अपरमपि तत्र हेतुं प्रदर्शयति। लिंगेन वा अथवा किंचित लिंगम आसज्य वक्ष्यामि इत्थम लिंगा संज्ञा वृद्धि शब्दे च तल्लिंगम करिष्यते नादैत् शब्दे। अत्र लिंगेन वा इत्युक्तं वर्तते। लिंगेन इत्यस्य किं तात्पर्यम्? लिंगेन चिह्नेन। तो किं चिह्नं तत्र भेद संज्ञावाचक शब्देषु तल्लिंगम च संज्ञिषु न भवेत्। तो किंचित् लिंगम आसज्य वक्ष्यामि इति भगवान् भाष्यकारः समादधाति। अत्र एतस्य व्याख्यानं कैयटः करोति कलादिना वर्णदोषेण इत्यर्थः। कलादिना वर्णदोषेण ये तत्र कलादिदोषाणां तत्र गणना पश्वसान्निके कृता वर्तते। वर्णानाम् उद्देशः कलादिदोष प्रशान्तये कलादिदोष रहित वर्णबोधाय तत्र वर्णानाम् उपदेशः वर्तते। कलादिदोष निवृत्त्यर्थम् इति लिखितं तत्र वर्तते। तो तत्र कलादिना वर्णदोषेण लिंगेन आसज्य वक्ष्यामि इत्थं लिंगा संज्ञा एवं रूपेण तत्र कैयटः समाददाति। एवमेव तत्र वृद्धि शब्दे तल्लिंगम करिष्यते। लिंगम चिह्न, तो तच्चिह्न युक्तं यद् वृद्धि पदं तत्संज्ञावाचकं भवति एवं रूपेण ज्ञानं भविष्यति। किन्तु यत् संज्ञिवाचकम् आदैच् इति पदं वर्तते तत्र न भविष्यति। एतत् लिंगयुक्तं संज्ञावाचकम् एतत् लिंगेन अयुक्तं संज्ञिवाचकं पदम् एवं रूपेण तत्र ज्ञानं भविष्यति। अत्रापि आक्षिपति भाष्यकारः इदं तावत् अयुक्तम्। किंचित् लिंगम आसज्य वक्ष्यामि इत्थं लिंगा संज्ञेति वृद्धि शब्द लिंगम करिष्यते नादै शब्द इति यत् कथनं भवतः वर्तते तद् युक्तं नास्ति, युक्तिसंगतं नास्ति, अयुक्तम् इति वदति। कथम् अयुक्तं वर्तते? यद्यपि सिद्धांत सिद्धये अनेके हेतवः प्रदीयन्ते आचार्यैः, तत्र कः हेतुः अधिकः तर्कसंगतः
कश्चन इत्यविचारः आचार्येण क्रियते। अतएव लिंगेन वा अयमपि हेतुः प्रदर्शितः किंतु सः तर्कसंगतः अस्ति न वा इतावत् विचारः। अर्थात अयम हेतुः तर्कसंगतः नास्ति, इदं तावत् अयुक्तम्। इदम अर्थात लिंगेन किंचित लिंगासज वक्ष्यामि यत् कथनं वर्तते तत् अयुक्तं वर्तते, अर्थात युक्तिसंगतं नास्ति। कथं युक्तिसंगतं नास्ति? एतस्मादपि हेतोः अधिकं संगतं तत्र कारणं दत्तं वर्तते पूर्वमेव आचाराचारादि यत्तावदुच्यते आचाराचारादि। तदा प्रश्नः भवति, भवतु भवान् कथयति तत्र लिंगेन वा इति यत् हेतु प्रदर्शनं वर्तते तत् अयुक्तं, तो अत्र अयुक्तता का वर्तते? का अयुक्तता अर्थात कः दोषः अत्र लिंगेन वा इति हेतुना तत्र तथा ज्ञानेन? तदा उच्यते तमेव उपालभ्य अगमकम ते सूत्रम इति तस्यै पुनः प्रमाणीकरणम इत्येतत् अयुक्तम्। अर्थात यह हेतु पूर्वं दोष रूपेण दत्तः भवता निंदितश्च तस्यैव हेतोः स्वीकारः यः विद्यते स एव अयुक्तः। तमेव उपालभ उपलभन तत्र विनिन्द्य तस्य निन्दां विधाय अगमकं ते सूत्रम् तस्य अर्थात तत्र कलादोषाणां तत्र गणना कृता वर्तते। तो कलादोषरहिताः वर्णाः उपदेष्टव्याः एव रूपेण तत्र समाहितम्। अतः कलादिदोषयुक्तः यः वर्णः सः तत्र गमकः नास्ति, प्रमाणं न भवति इति अगमकं ते सूत्रम्। तस्यै पुनः प्रमाणीकरणं लिंगेन वा इति रूपेण तत्र यत् प्रमाणीकरणं भवति अर्थात् लिंगेन वा इति हेतुना तत्र संज्ञासंज्ञिभावः साध्यते, तत् अयुक्तं, शोभनं नास्ति। तात्पर्यं यः दोषः पूर्वम् उक्तः अधुना कथं गुणः स सञ्जातः? स दोषस्तु अत्रापि विद्यते इति कृत्वा तस्य दोषस्य आश्रयणं युक्तिसङ्गतं नास्ति। अतः आचार्याचारात् यः हेतुः वर्तते स एव हेतुः शोभना वर्तते। एवमेव तत्र अपरितुष्यन् खल्वपि भवान् अनेन परिहारेण भवान् खल्वपि अपरितुष्यन् अनाकृतिर्लिंगेन वा। तत्र अनाकृतिः यः हेतुः दर्शितः, लिंगेन वा यः हेतुः दर्शितः, एवं तत्र अयं परिहारः यः वर्तते अनाकृतलिंगेन वा, तो अपरितुष्यन् उक्तः वर्तते। अर्थात तत्र अत्र त्वयापि परिहारान्तरं ब्रुवता आचारो न प्रमाणत्वेन आश्रितः। अनेन क्या है? यदा तस्य समाधानं जातम् आचार्याचारात् इत्यनेन पुनः अनाकृतिः यत् कथनं लिंगेन वा इति कथनं कथं वर्तते? सिद्धान्तस्य समाश्रयणात् कार्यविशेषस्य सिद्धौ सत्यां पुनः हेत्वन्तर प्रदर्शनं सूचयति यत् यः सिद्धान्तः समाश्रितः तत्र भगवतः परितोषः नास्ति। अतएव अनाकृतिः लिंगेन वा इत्युक्तं वर्तते। अतएव भगवान् भाष्यकारः प्रतिपादयति अपरितुष्यन् खल्वपि भवान् अनेन परिहारेण अनाकृतिः लिंगेन वा इत्याह। तत्र आक्षेपः पुनः भवति तच्चापि वक्तव्यम्
तथा लिंगेन वा इत्येव वक्तव्यम अनाकृति संज्ञा इत्येव वक्तव्यम। किं वक्तव्यं वा अर्थात न वक्तव्यम् इत्यर्थः। एतस्य आवश्यकता नास्ति। यद्यपि एतत् उच्यते अथवा एतर्हि इति संज्ञा न वक्तव्य, लोपश्च न वक्तव्य। संज्ञा लिंगम अनुबंधेषु करिष्यते न च संज्ञायाः निवृत्तिः उच्यते स्वभावतः संज्ञा निवर्तते तेन अनुबन्धानामपि निवृत्तिर्भविष्यति। अत्र लिंगेन वा यः हेतु तस्य विषये उच्यते। यद्यपि एतत् उच्यते भवतां तत्र लिंगेन इति उच्यते, किन्तु यल्लिंगं तत्र वर्तते तस्य लिंगस्य इति संज्ञा लोपश्च वक्तव्यो भवेताम्। तर्हि किं स्यात्? तदा पूछते अथवा एतर्हि इति संज्ञा न वक्तव्य। तत्र यल्लिंगं वर्तते तस्य लिंगस्य इति संज्ञापि न करणीया, लोपश्चापि न वक्तव्य। यतो यत् संज्ञा से भवति तस्य लोपो विजायते। संज्ञापि न वक्तव्य, लोपश्चापि न वक्तव्य। तर्हि कथं तस्य निवृत्तिर्भविष्यति? लिंगस्य संज्ञा लिंग अनुबंधेषु करिष्यते। तो संज्ञा लिंगम अनुबंधेषु करिष्यते। यत् संज्ञालिंग तत्र अनुबंधेषु तस्य करणं भवेत्। तो न च संज्ञायाः निवृत्ति उच्यते। तत्र संज्ञायाः निवृत्ति न कदापि भवति। तो स्वभावतः संज्ञा निवर्तते। संज्ञायाः निवृत्ति न क्रियते, तो संज्ञा स्वयमेव तत्र निवर्तते। एतस्य किं तात्पर्यो? स्वभावतः संज्ञा निवर्तते। एतस्य तात्पर्यम् इत्थमस्ति, संज्ञा संज्ञिनं प्रत्याय निवर्तते इत्यर्थः। प्रत्याय तत्र बोधं कारयित्वा संज्ञा संज्ञिनं संबोध्य संज्ञाप्य निवर्तते इत्यर्थः। तो संज्ञा स्वयमेव निवर्तते, संज्ञिनं तत्र बोधयित्वा निवर्तते इत्यर्थः। तो एवं स्वीकारे तत्र स्वभावतः संज्ञा निवर्तते तेन अनुबंधानामपि निवृत्तिर्भविष्यति। तो ये अनुबंधः तत्र संज्ञा शब्दे कथिताः। यदा संज्ञा संज्ञिनं प्रत्याय निवर्तते संज्ञयै से ते तत्र ये अनुबंधः तेषामपि निवृत्तिः स्वतः भविष्यति। तत् इत संज्ञाकरणस्य तेषां लोप विधानस्य आवश्यकता नास्ति। अतः लिंगेन वा इति हेतुरपि वक्तुं शक्यते इति एतस्य तात्पर्यम्। अत्र विचारः क्रियते कथं तत्र इति संज्ञां विना निवृत्तिर्भविष्यति, कथं तत्र लोपस्य आवश्यकता न भविष्यति। यतो हि यथा वृद्धिरादैच आयदाच वृद्धि संज्ञा हो, तो वृद्धि शब्दस्य तत्र विधानं न भवति। तेषां शक्तिग्रहः क्रियते। वृद्धिपदेन आदैचः बोधव्याः, गुणपदेन अनेकः बोधव्याः। एवं रूपेण कश्चन शक्तिज्ञानं क्रियते, शक्तिग्रहः क्रियते। चेत् कस्यचित् विधानं भवति, तो विधाने यदि अनुबन्धः भवन्ति तत्र यद् विधानं तत्र आदेशरूपेण भवति, विधानं या प्रत्यादिरूपेण भवति। तो तेषां यद् विधानं वर्तते तत् अपूर्वकथनस्य सत्त्वात् सह उपदेशत्वेन सह गृह्यते। उपदेशे विद्यमानस्य अनुबन्धस्य संज्ञा भवति, तस्य लोपायि सूत्रेण तस्य लोपोऽपि जायते। किन्तु अत्र कस्यचित् विधानं न भवति, केवलं शक्तिग्रहः क्रियते, शक्तिज्ञानं क्रियते। तो यह संज्ञावाचकः शब्दः यस्य अर्थविशेषे शक्तिः स्वीक्रियते संज्ञासूत्रैः, सः संज्ञावाचकः शब्दः
संगीनम प्रत्ययाय कृतकार्यो भवति। तो तस्य आदेशादिरूपाभावात् तत्र संज्ञादिकं कार्यमपि न भवति। तस्य लोप इति लोप कार्यस्यापि आवश्यकता नास्ति इति कृत्वा लिंगस्य तत्र लिंग संबंधस्य तत्र संयोजनेपि न काचित् हानिः न काचित् विप्रतिपत्ति इति तत्र भवति। अतएव कथे यद्यपि एतत् उच्यते अथवा एतर्हि इति संज्ञा न वक्तव्या लोपश्च न वक्तव्य। संज्ञा लिंगम अनुबंधेषु करिष्यते, ये अनुबंधाः सन्ति तत्र करिष्यते, न च संज्ञायाः निवृत्तिरुच्यते। कथं? स्वभावतः संज्ञा निवर्तते। स्वभावतः नाम संगीनं प्रत्याय संज्ञा निवर्तते, कृतकार्या भवति इत्यर्थः। तेन अनुबन्धानपि निवृत्तिः स्वयमेव भविष्यति, तत्र तस्य संज्ञा आवश्यकता नास्ति। एवं रूपेण सतर्केण भगवता भाष्यकारेण प्रतिपादितं यद्यपि तथापि स्वयमेव भाष्यकारः कथयति सिद्ध्यत्येव। हाँ, एवं रूपेण तत्र भवितुमर्हति, किन्तु एतत् कार्यं भगवता पाणिनिना स्वीकृतं नास्ति। यतो हि पाणिनिः यस्य कस्यापि निवृत्तिं विदधाति तो इति संज्ञां विधाय तस्य लोपः इति लोपशास्त्रेण तस्य निवृत्तिं विदधाति। अतः किमपि स्वतः न निवर्तते पाणिनि सिद्धान्त। यत् किमपि कार्यं भवति सूत्रैरेव तत्र भवति। सूत्रं विना स्वतः विधानं न भवितुमर्हति, अतएव अपाणिनीयं भवति। यतो हि अनन्तस्थलेषु दोषविशिष्टपठने आनुनस्याख्यादिवत् प्रतिज्ञा विधाने अत्र दुर्गेयतापि आगच्छति। अतः अपाणिनीयस्य एतस्य तत्र हेतोः सत्त्वात् लिंगेन वा इति हेतुः अत्र न स्वीक्रियते। तेन किं करणीयं? भगवान् भाष्यकारः कथयति, यतो हि भगवता पाणिनिना यत् किमपि लिखितं विहितम् उपदिष्टं वर्तते तत्सर्वमपि अतीव समीचीनमस्ति। किमपि तत्र तर्कहीनं न वर्तते, असंगतं नास्ति। अतः एव भाष्यकारः सिद्धान्ततया उपस्थापयति यथा न्यासमेव अस्तु वृद्धिरादैच यथा तत्र लिंगम भिन्नम अर्थात किमपि लिंगम यत्र नास्ति तादृशं सामान्यं यत् सूत्रं वर्तते तथैव तस्य स्वरूपमस्तु। किमपि तत्र लिंगकरणादिकं तत्र न करणीयमित्यर्थः। अत्र यथा न्यासमेव अस्तु चेत् भवान् वदति तर्हि यः आक्षेपः पूर्वमुक्तः ननु चोक्तं संज्ञाधिकारः संज्ञा संप्रत्ययार्थः इतरथा ह्यः संप्रत्ययः यथा लोके एवं रूपेण यः कश्चन विचारः पूर्वं दत्तः तस्य दोषस्य किं स्यात्? अत्र यः दोषः दत्तः वर्तते संज्ञाधिकारः संज्ञा संप्रत्ययार्थः इतरथा यः संप्रतो यथा लोके एवं रूपेण यः विचारः दत्तः तर्कथम्? भगवान् भाष्यकारः सम्यक् प्रतिपादयति यत् लोक विचारः भिन्नः व्याकरण विचारः भिन्नः। लोकः यः भवति सः लोक व्यवहारं दृष्ट्वा नियमं रचयति। व्याकरणशास्त्रं तु शब्द प्रयोगान् दृष्ट्वा नियमान् स्थापयति। तत्रापि शिष्ट प्रयोगान् दृष्ट्वा अशिष्ट प्रयोगान् दृष्ट्वा तस्य नियमाः न भवन्ति। न यथा लोके तथा व्याकरणे। अतएव भगवान् भाष्यकारः भगवतः पाणिनेः विषये कथयति
प्रमाणभूत आचार्यो दर्भ पवित्रपाणि शुचावकाशे प्राङ्मुख उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म तत्राशक्यं वर्णेनाप्यनर्थकेन भवितुं किं पुनरीयता सूत्रेण। अत्र प्रमाणभूतः इति शब्दः वर्तते। प्रमाणभूतः इति शब्दस्य अत्र कैयटः अर्थं विदधाति प्रामाण्यं प्राप्तः इत्यर्थः। प्रमाणभूतः इति शब्दस्य अत्रापि कश्चन विचारः भवति यत् भूधातोः कति अर्थाः भवन्ति। भूसत्तायाम् इत्युक्तं वर्तते। तो सत्ता विद्यमानता इति भवति। भूधातोः तत्र प्राप्तार्थः यः अत्र दत्तः वर्तते, तो तत्र प्राप्तार्थः सूचितः, प्राप्तः एवं रूपेण कथितः वर्तते। एतस्य किं तात्पर्यम्? अत्र उच्यते स्वयमेव तत्र कैयटः भूप्राप्तो इत्यस्य आधृषाद्वा इति निजभाव पक्षे रूपम्, अर्थात् भूप्राप्तो इति धातुः वर्तते, तस्य भूधातोः अत्र अर्थः वर्तते भूसत्तायाम् इति धातोः तत्र प्रमाणभूत इत्यत्र भूधातोः प्रयोगः नास्ति। तत्रोच्यते सः धातुः तु ण्यन्त वर्तते, चुरादिगणे पठितः, तदा उच्यते आदृशाद्वा इति निजभाव पक्षे एतत् रूपं वर्तते। वृत्तिविषये च प्रमाण शब्दः प्रामाण्ये वर्तते, अर्थात् वृत्तिविषये प्रमाण शब्दः प्रामाण्ये वर्तते। प्रमाण शब्दः प्रामाण्यवाचकः, भूत शब्दः तत्र प्राप्तवाचकः एवं रूपेण प्रामाण्यं प्राप्तः इत्यर्थः कैयटेन प्रतिपादितः। एतस्यैव तत्र समर्थनं विदधाति नागेशभट्टोऽपि। भवतेर्जन्मार्थत्वेन अभूत तद्भाव प्रतीत्या च्वौसति प्रमाणीभूत इति स्यात् तत् अविवक्षायां प्रमाणम् आचार्यः प्रकारान्तरेण भूतः इत्यर्थः स्यात्। अर्थात् भूधातुः तत्र जन्मार्थे भी वर्तते। तस्मात् आकाशात् सम्भूतः एवं रूपेण तत्र पुराणादौपि तत्र एतस्य अयं पुत्रः अभवत्, धुन्धुः तस्य सुतो अभवत् एवं रूपेण तत्र उत्पत्तिरूपः अर्थोऽपि भवति। तो तेन जन्मार्थत्वेन भूत तद्भावस्य प्रतीत्या अत्र ची प्रत्यये सति प्रमाणीभूतः इत्यर्थः स्यात्। तस्य यदा अविवक्षा क्रियते तर्हि प्रमाणभूत शब्दः प्रमाणस्य वाचकः स्यात्, प्रमाणाचार्यः। तो एवं रूपेण प्रकारान्तरेण भूतः इत्यर्थोऽपि स्यात् इति कृत्वा अत्र प्रामाण्यं प्राप्तः इत्यर्थः कैयटेन विहितः। एवं रूपेण अत्र विचारः सञ्जातः। तो प्रमाणभूत आचार्यः दर्भपवित्रपाणिः। दर्भपवित्रपाणिः इत्यस्य किं तात्पर्यम्? दर्भेण निर्मितं यत् पवित्रं तत्पवित्रेण तस्य पाणिः संयुक्तः वर्तते। दर्भेण युक्तः पाणिः, पाणिः नाम तत्र यतो हि उभयोः करयोः तत्र पवित्री धारणं क्रियते इति कृत्वा तत्र दर्भ पवित्रे तत्र पाण्योः यस्य स दर्भ पवित्र पाणि, अर्थात दर्भ पवित्र संयुक्त हस्तौ, हस्तः एवं रूपेण तत्र दर्भ पवित्र धारण से का आवश्यक, यतो हि पवित्र धारणं प्रायः क्रियते यदा तत्र
संध्यादिकर्मणि जपादिकर्मणि यागे कर्मणि तत्र क्रियते सामान्येन तथा तस्य आवश्यकता नास्ति। कथं दर्भपवित्रपाणित्व पाणिः इति विशेषणम् अत्र वर्तते भगवतः पाणिनेः, अत्र किं तात्पर्यम् एतस्य? यद्यपि अत्र एतस्य समाधानं प्रमादाभावं दर्शयति इत्यर्थः। प्रमादस्य तत्र अभावः स्यात्। प्रमाद इत्यस्य अर्थः उद्योतेन पिशाचादि सम्बन्धः, अर्थात पिशाचादि सम्बन्धाभावं दर्शयति पवित्रपाणि इत्यनेन तत्र सूच्यते। एवं अर्थः एतस्य विहितः वर्तते, किन्तु एतस्य जनस्य अत्र भिन्नः एव तत्र विचारः वर्तते। यतो हि ग्रन्थरचना अपि ज्ञानयज्ञः, ज्ञानयज्ञेऽपि तत्र अन्येषु यागेषु ये नियमाः स्वीक्रियन्ते तेषाम् अत्रापि स्वीकारस्य आवश्यकत्वात् अत्र दर्भपवित्रपाणित्वं भगवतः पाणिनेः वर्तते इति वक्तुं शक्यते। तेन पवित्रकार्ये सर्वमपि पवित्रं करणीयम् इति कृत्वा दर्भपवित्रपाणि। अतएव शुचावकाशे इत्युक्तं वर्तते। शुचावकाशे इत्यस्य किं तात्पर्यम्? तो शुचावकाशे इत्यस्य तत्र पवित्र समयः अवकाशानां यत्र कश्चन अन्ये जनाः वार्तादि विधानाय न भवन्ति एवं भूतः यः समयः ब्रह्म मुहूर्त समयः, अर्थात् रात्रेः चतुर्थयामः एवं शुचावकाशः स एव वर्तते। यतो हि तस्मिन् समये अन्ये जनाः तत्र केचन सुप्ता भवन्ति, केचन स्वस्वकर्मणि अभिरताः भवन्ति इति कृत्वा तत्र जनानां तत्र स्थितिः न, अन्य जनानां स्थितिर्न भवति इति कृत्वा पवित्र समयोपि भवति। तो शुचावकाशः प्राङ्मुखः उपविश्य यानि शुभकर्माणि क्रियन्ते तानि सर्वाणि तत्र प्राङ्मुख उपविश्य एव क्रियन्ते इति कृत्वा एतादृशं कथनं वर्तते। उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म। महता इत्यस्य किं तात्पर्यं? महता प्रयत्नेन इत्यस्य कैयटः एतस्य तत्र विचारं वदति। मनः प्रणिधानं दर्शयति महता इति शब्देन। एतच्च सर्वागमात् बोद्धव्यम्, अर्थात् महता प्रयत्नेन मनः सम्यक्तया समाधियुक्तं विधाय तत्र सूत्राणि रचयति। एतच्च सर्वागमात् बोद्धव्यम् इति लिखितं वर्तते। एतस्य किं तात्पर्यम्? अत्र नागेशभट्टः आगम इति शब्दस्य अर्थं विदधाति। सम्प्रदायः प्राकृतभाष्योक्तिर्वा। आगम इति शब्दस्य सम्प्रदाय इत्यर्थो भवति, प्रकृतभाष्योक्तिः इत्यपि अर्थः नागेशभट्टेन अत्र विहितः सम्प्रदाय तत्र आगमिति। तो सर्वागमात् बोद्धव्यम्, अर्थात् सर्वात् आगमात् तत्र ये परंपरातः बोद्धव्यम्, अर्थात् एवं भाष्योक्तिः वर्तते सर्वात् बोद्धव्यम्। एवं आनार्थके परिहृते संज्ञा संप्रत्याय पक्षान्तराणि प्रश्नमुखेन प्रतिक्षिपति किं पुनरीता सूत्रेण। तात्पर्यं किमस्ति? महता प्रयत्नेन सूत्राणि प्रणयति स्म। तो सूत्राणि प्रणयति स्म, अर्थात यानि सूत्राणि सर्वाणि सूत्राणि
भगवान् पाणिनिः प्रणयति स्म, तेषां प्रणयनं कृतवान्। तत्र अशक्यं वर्णेनापि अनर्थकेन भवितुं, तत्र एकः वर्णोऽपि अनर्थकः न भवितुमर्हति। किं पुनः इयता सूत्रेण, अर्थात् यत् सम्पूर्णं सूत्रं वर्तते तस्य तत्र व्यर्थतायाः तु कश्चन प्रश्नः एव नास्ति। अत्र एतस्मिन् विषये तत्र वर्णेनापि अनर्थकेन इति विषये नागेशभट्टः किञ्चित् विचारयति। अयं विचारः तस्य लघु शब्देन्दुशेखरेपि समागतः। सः कथयति, यद्यपि भगवान् भाष्यकारः इत्थं कथयति यत् तत्र अशक्यं वर्णेनापि अनर्थकेन भवितुं, किन्तु बहुत्र सूत्राणां सूत्रघटकपदानां तत्र खण्डनं कृतवान्, तस्य तत्र प्रत्याख्यानं कृतवान्। तो तस्य प्रत्याख्यानस्य तथा भूतस्य सत्त्वात् तत्तु प्रत्याख्याने तत्सूत्रं तत्पदं तत्र अनर्थकमेव भवति। तो कथम अनर्थकत्वं भगवता भाष्यकारेण अत्र कथितं, तत्र शक्यं वर्णापि अनर्थकेन भवितुमिति। तदा उच्यते तत्र पारायणे सर्वेषाम् अदृष्टार्थत्वेपि दृष्टप्रयोजनराहित्यरूपम् अनर्थक्यं वर्णपदसूत्राणाम् अस्त्येव इति न वक्ष्यमाण सूत्रादि प्रत्याख्यानः संगते। अर्थात एतेषां सूत्राणां तत्र अदृष्टार्थत्वमपि वर्तते, दृष्टार्थत्वमपि वर्तते। तो अदृष्टार्थत्वेन सर्वेषां सूत्राणां सार्थकत्वम् अस्त्येव, सूत्राणामपि सूत्रघटकपदानामपि वर्णानामपि सार्थक्यं वर्तते। किन्तु प्रत्याख्यानस्य यत् स्वरूपं वर्तते तत्र दृष्टप्रयोजनम् अस्ति, दृष्टप्रयोजनराहित्यं वा वर्तते। तादृशम् अनर्थकत्वं वर्णपदसूत्राणाम् अस्ति। अतः वक्ष्यमाणसूत्रादि प्रत्याख्यानानां तत्र असंगतिर्न भवति एव रूपेण प्रतिपादितम्। किन्तु एतस्मिन् विषये एतस्य जनस्य कश्चन भिन्नः विचारः वर्तते। अयं जनः मन्यते यत् भाष्यकारः केवलं तस्य सूत्रस्य राहित्ये, तत्सूत्रघटकपदस्य राहित्ये, तत्सूत्रघटकवर्णस्य राहित्ये सत्यपि एतस्य लक्ष्यस्य कथंचित् सिद्धि भवितुम् अर्हति। किन्तु तस्य लक्ष्यस्य सिद्धये तत्पदस्य, तत्सूत्रघटकसूत्रस्य, तत्सूत्रघटकपदस्य, तत्सूत्रघटकवर्णस्य वा प्रत्याख्यान विषये यादृशः भूयान् विचारः भवति, तद्दृष्ट्या तत्सूत्रस्य, सूत्रघटकपदस्य, सूत्रघटकवर्णस्य वा तत्र सत्तायाः स्वीकारे एव लाघवं वर्तते प्रत्याख्यानापेक्षया। अतएव बहुत्र महामहोपाध्यायेन नागेशभट्टेनापि तथा प्रतिपादितं, न केवलं कंठतालुलादिविघातकृतमेव गौरवं भवति, न पुनः तत्र ज्ञानकृत गौरवं भवति इति राजाज्ञा अस्ति। अनेन स्पष्टं भवति भगवान् पाणिनिः सरलरीत्या तत्र लक्ष्यसिद्धये एतानि सूत्राणि, तत्तत्सूत्रघटकानि तानि च पदानि, ते च वर्णाः एवं रूपेण उपदिष्टाः सन्ति, येन सरलया रीत्या तेषां
लक्ष्याणां सम्यक्तया सिद्धिर्भवेत्। अतएव भाष्यकारेण यत्र उत्तरे तत्र शक्यं वर्णेनापि अनर्थकेन वर्णः अपि अनर्थकः तत्र नास्ति। कथम एता सूत्रेण सूत्रस्य तु व्यर्थता न भवितुमर्हति इत्येव भगवता भाष्यकारेण सम्यक्तया प्रतिपादितम्। अतः न किमपि सूत्रं न च सूत्रघटकं पदं न च सूत्रघटकः कश्चन वर्णः तत्र अनर्थकः वर्तते इत्येव मत्वा तत्र शक्यं वर्णेनाप्यनर्थकेन भवितुम् इति भाष्यकारस्य कथनं वर्तते। अतएव भगवान् भाष्यकारः यत्र कथयति किमेतद् वक्तव्यं न वक्तव्यम् एतस्य किं तात्पर्यं न वक्तव्यं या एतस्य प्रत्याख्यानमेव न्याय्यम् इत्यपि वक्ति सर्वत्र। एतस्य किं तात्पर्यं स्यात् भगवतः भाष्यकारस्य कथनस्य। एतस्य तात्पर्यम् इत्थमेव वर्तते यत् एतत् प्रत्याख्यानं यत् मया पतञ्जलिना क्रियते तत् एतस्य सूत्रस्य सूत्रघटकस्य पदस्य सूत्रघटकवर्णस्य अपेक्षया ये हेतवः अत्र दर्शिताः तत्र उच्चारणकृतं गौरवस्य परिहाराय दत्ताः वर्तन्ते। अर्थात तेषाम् उच्चारणं विनापि एतानि लक्ष्याणि सिद्धानि स्युः एतेषाम् उच्चारणम् आवश्यकं नास्ति। किन्तु तदर्थम् एतत् सूत्रं सूत्रघटकं पदं सूत्रघटकवर्णः प्रत्याख्यायति इति वक्तुं शक्यते। किन्तु चेत् सामान्येन विचार्यते तदा एतत् किमपि तत्र अनर्थकं नास्ति इत्येव तस्य स्वरूपमस्ति इति स्वीकरणीयम्। अन्यथा अत्र वदतो व्याघातदोषः स्यात् यतो हि कुत्रापि एतद् भाष्यकारेण नोक्तं यस्य प्रत्याख्यानं वर्तते तत् अनर्थकमेव न च तथा यथा तत्र नागेशेन प्रतिपादनं तादृशप्रतिपादनमपि भाष्यकारेण कुत्रापि न विहितं वर्तते। इयं कल्पना तु केवलम् एतस्य भाष्यस्य संगतिबोधनाय एव तत्र विदुषा नागेशेन कथितं यतः तेषां दृष्ट्या तत् युक्तसंगतं वक्तुं शक्यते किन्तु एतस्य जनस्य दृष्ट्या तत् युक्तसंगतं नास्ति। यतो सम्भवति प्रयोजने संभवदृष्टफलकत्वे दृष्टफलकल्पनायाः अन्यायत्वादिरीत्या दृष्टफलकल्पना एव ज्यायसी इति कृत्वा प्रत्याख्यानं तादृशम् उचितं नास्ति इत्येव वक्तुं शक्यते। यतो हि समयः सञ्जातः अतः अद्य अत्रैव विरम्यते। अत्र एतस्मात् अग्रे विचारः श्वः भविता। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।